हरि ओम्। आरु सूर्य श्रोतॄणां स्वागतमस्ति। अत्र वयं श्री अरविन्दस्य दी मदर् इति आङ्ग्लपुस्तकस्य संस्कृत अनुवादं परिशीलयन्तः स्मः। भगवदुपकरणम् इति विषये सम्प्रति विभागत्रयात् चर्चा प्रचलति, प्रसङ्गः प्रचलति। इत्युक्ते तत्र परिणामं ये इच्छन्ति ते तत् परिणामस्य कृते किं निमित्तं परिणामं मानवः दिव्यमानवः भवतु इति एतत् परिणामस्य विषये परिणामनिमित्तं ये गन्तुम् इच्छन्ति तेषां गमनमेव साधना। अतः यः साधनं करोति सः साधकः खलु। अतः साधकः कीदृशः भवतु, तत्र दिव्यकर्म करणीयं, तद्विषये सर्वदा तद्विषये एव चिन्तनीयम् इत्यादिकं वयं पठन्तः स्मः। तत्र प्रथमविभागे तावत् तत्र दिव्यकर्म करोतु, तत्र श्रीमातुः कार्यं करोतु, तत्र इतोपि तस्य फलं किम् इत्युक्ते श्रीमातुः आनन्दः एव फलं, प्रतिफलम् इति विषयं चर्चितवन्तः। तदा एव द्वितीयविभागे अपि तत्र उपकरणम् इत्यस्य तत् अग्रे कथं तस्य विषये चिन्तनीयं, स्वकीय अहङ्कारादिकं यदा नागच्छेत् तदा अस्माकं प्रयत्नः भवतु इति अपि वयं पठितवन्तः। तत्र अन्तिमविषयः अन्तिमविभागः अस्ति, तस्मिन् उपकरणस्य विषये अन्तिमः प्रसङ्गः अस्ति। अस्याः सिद्धेः अन्तिम अवस्था तदा एव आगमिष्यति यदा भवन्तः भगवत्या श्रीमात्रा सह पूर्णतया एकीभविष्यथ। भवन्तः एकीभविष्यन्ति, आत्मानं च पूर्ववत् अपरं पृथग्भूतं व्यक्तिविशेषं यन्त्रं सेवकं कर्मिणं वा नानुभवन्तः वस्तुतः। तत्र श्रीमातुः एव शिशुं तस्याः चेतनायाः शक्तेः च सनातनांशम् अनुभविष्यन्ति। उत्तमः। आरम्भे किम् उक्तवन्तः, तस्याः कार्यं कुर्वन्तु, उपकरणम् इति भावना भवतु इति उक्तवन्तः खलु। तदा चिन्तयन्तः यदि गच्छामः अनन्तरं सा भावनापि निर्गच्छति इति वदन्ति। साक्षात् तत्र मातुः एव अहम् अंशभूतः इति विषयः भवति। शिशुः अहं, मातुः शिशुः अहम् इति विचारः भविष्यति इति अपि अत्र सूचयन्ति। सदा एव सा भवत्सु निवत्स्यति, भवन्तः च तस्यां। सा भवत्सु साधकेषु निवसति, साधकाः मातरि निवसन्ति। एषा सतत सरल स्वाभाविकी अनुभूतिः भविष्यति यत् भवतां सकलम् अपि चिन्तनम् अवलोकनं कर्म च भवतां श्वास उच्छ्वासः अंगभंगिः वा
తస్యాహ ఏవ ఉద్భవంతి తస్యాహ చ సంతి इति। इत्युक्ते अत्र एतत् सहजतया भवति, न्याचुरल् भवति। तत् विशेषरूपेण वयम् आलोच्य तदा व्यवहरणीयं न भवति। किमिति तत्र तत्र व्यवहारः एतत् स्वाभाविकी भविष्यति। अनुभूतिः, एषा अनुभूतिः सहजतया भवति इति वदन्ति। का अनुभूतिः? मातुः शिशुः अहम् इति अनुभूतिः। सर्वमपि तस्याः कारणात् एव मयि उद्भवन्ति। किमर्थम्? अहं तस्याः अंशः अस्मि इति कारणात् इति। इदमपि तत्र बोधिष्यथ, द्रक्ष्यथ, अनुभविष्यथ इत्युक्ते तत्र बोधिष्यन्तु, पश्यन्तु, तत्र अनुभवमपि प्राप्नुवन्तु इति अपि यत् वदन्ति। यत् भवन्तः तया एव स्वगर्भात् सृष्टाः व्यक्तयः शक्तयः तया एव लीलार्थं स्वान्तरात् बहिरानीताः सन्तः अपि भवन्तः सदा तदन्तरे सुरक्षिताः। भवतां सत्ता, चेतना, शक्तिः, आनन्दः च तस्याः एव सत्तायाः, चेतनायाः, शक्तेः, आनन्दस्य च अंशः इति। एतदपि केवलं क्रीडार्थं सा बहिः आनीतवती इति भावना। वयं वयम् अन्याः इति यदि चिन्तयामः तर्हि तत्र तस्याः शिशुः इत्युक्ते तस्यामेव वयं स्मः इत्युक्ते अर्थः केवलं क्रीडार्थं बहिः दृश्यमानः स्मः, परन्तु सर्वमपि तस्याः एव। अस्मासु यदस्ति तत्सर्वमपि तया तत्र विनिहितम् एव, तया दत्तम् एव। यदा एषा स्थितिः पूर्णतां प्राप्स्यति तस्याः विज्ञानमय शक्तयः च तत्र भवतः युष्मान् निर्बाधं परिचालयितुं शक्ष्यन्ति। तदा भवन्तः दिव्यकर्मसु सिद्धकर्मिणः भविष्यन्ति। भवतां ज्ञानं, संकल्पः, कर्म अमोघं, सरलं, ज्योतिर्मयं, सहजस्फुरितं, निर्दोषं च भविष्यति। एतत् सर्वमपि परमेश्वरात् विनिसृतः प्रवाहः, विनिसृतः प्रवाहः सनातनस्य दिव्यगतिः भविष्यति। अतः सा एव अस्मासु स्थित्वा अस्मान् यदि कारयति कार्यं तत्र अस्मद्वारा सर्वं सा तत्र निर्वहणं करिष्यति इत्युक्ते तदेव परमानन्दः। भवितव्यं तदेव, चिन्तनीयं तदेव इति वदन्ति। एतावता त्रिषु विभागेषु वयं पठितवन्तः। कृपया पुनः निवेदयामि, सर्वेपि पूर्वमेदभवत् अद्यतनमपि स्वीकृत्य त्रयमपि एकवारम् अर्धघण्टा भवति उपविश्य शृणुमः तर्हि भगवद् उपकरणस्य विषये अत्र श्री अरविन्दस्य कथनं सम्यक् अवगच्छति। अतः अवगच्छामः, आचरामः। जयतु जयतु संस्कृतं, जयतु जयतु भारतम्।